अथ श्री नर्मदाष्टकम् सबिन्दु सिन्धु सुस्कलत्तरङ्गभङ्गरञ्जितम् द्विषत् पाप जात जातका देवारि संयुतं कृतान्त दोतकालभोत प्रेति हारि वर्मदे त्वदीय पाद पङ्कजं नमामि देवि नर्मदे त्वदम्बुले नदी न मे न दिवसम्प्रदायकम् कलोमलो गभार हरि सर्वतीर्दनायकम् समच्च कश्चन कचक्रवाक चक्र शर्मदे पाद पङ्कजं नमामि दे नर्मदे महागभीर नीरपुरपदुत भोतलम् मस्तपातकारि दरिदापदाचलम् जगल्लय महाभजे मृकुण्डसो नर्मदे त्वनीय पादपङ्कजं नमामि देवि नर्मदे तथैव मे भजं यदा मृकुण्डसौनसौनकासुरारि सेवेदं सदा पुनर्भवाद्विजन्मजं भवद्दुःखर्मदे त्वदीयपादपङ्कजं नमामि पङ्कजं देवि नर्मदे अलक्षलक्ष लक्ष किन्न रामरासुराधि पूजितम् सुलक्ष नीरतीर लक्ष पूजितम् वसिष्ठ शिष्ट पिप्पलादि कर्दमादि शर्मदे त्वदीयपाद पङ्कजं न देवि नर्मदे सनत्कुमार नाचिकेत कश्य पाद्रिषत्पदे धृतन्त्रिकेयमानने सुरदाधिषट् प्रदे रविन्दुरन्ति देव देवराज कर्म शर्मदे त्वदीय नमामि देवि नर्मदे अलक्ष लक्ष लक्ष पाप लक्ष सारसायुतं ततस्तु जीव चन्तु तन्तु भुक्ति विरिञ्चि विष्णुशङ्कर स्वक् य धाम वर्मदे त्वदीयपादपङ्कजं नमामि देवि नर्मदे अहो स्वनं श्रुतं महेशिके शिके तदाटके किरात सूत पाडवे सु पण्डिते षटे नटे दुरं ततापतापहारि सर्वजन्तु शर्मदे त्वदीयपादपङ्कजं नमामि देवि नर्मदे इदन्तु नर्मदा स्तन्त्रिकालमे वजे सदा पठन्ति ते निरन्तरं न यान्ति कदा सुलभ्य देह दुर्लभम् महेशदामगौरवम् पुनर्भवानरौरवै विलोकयन्ति रौरवम् इति श्रीमत्परम हंस वयो राजकाचार्यस्य श्रीगोविन्द भगवत् पूज्य कृतौ श्रीनर्मदाष्टकम् सम्पूर्णम् ॐ शान्ति शान्ति शान्तिः